राम राम राम। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। शारदा शारदाम्बोजवदना वदनाम्बुजे, सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत्, तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। असाध्य साधक स्वामिन् असाध्यं तव किं वद, रामदूत दया सिंधो मत्कार्यं साधय प्रभो। राम राम राम. Welcome to all of you for today's class of Learn to Chant Vishnu Sahasranama Stotram. I guess in the last class when we learned the shlokas, many of you would have put a special request or special prayer for the God, that the shlokas that we learned in the last class were slightly tough. How I wish there was one more chance to learn the same shlokas once again. So what Bhagavan did was, Bhagavan heard all of your prayers, all of our prayers, and he said, okay, let's learn the shlokas, same shlokas once again. And he ensured that we don't record the class. So last class was not recorded, hence we might have to redo it. So we will learn the shlokas once again for the benefit of all the people, all of you who, if you want to listen once again. We might not go as deep as what we learned in the last class, like each and every letter, but we will relearn the shlokas at high level today once again, and then we will continue with the newer shlokas. So that will get started. ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. शिवानी. नारायणं नमस्कृत्य नरं चैव नरोत्तमं, देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्. व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं, पराशरात्मजं वन्दे शुकतातन्तपोनिधिम्. व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे, नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः. अविकाराय शुद्धाय नित्याय परमात्मने, सदैकरूपरूपाय विष्णवे सर्वजिष्णवे. यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते, नमस्तस्मै विष्णवे प्रभविष्णवे. ॐ नमो विष्णवे प्रभविष्णवे. श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः, युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत. श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके
मृत्युं वाप्येकं परायणं स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किञ्जपन्मुच्यते जन्तुः जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च। अनादिनिधनौ विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमयो महत्तेजः परमयो महत्तपः परमयो महद्ब्रह्म परमय्यः परायणम्। पवित्राणां पवित्रय्यः मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवः भगवान् देवकीसुतः। अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयन्तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। Okay. So from here we will learn once again so that it's also there for recording, and since these are little longer lines, this will also be revision for all of us. ॐ अस्य श्री विष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः
श्रीवेदव्यासो भगवान् ऋषिः श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः अनुष्टुप् छन्दः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजम् अमृतांशोद्भवो भानुरिति बीजम् अमृतांशोद्भवो भानुरिति बीजम् देवकी नन्दनस्रष्टेति शक्तिः देवकी नन्दनस्रष्टेति शक्तिः देवकी नन्दनस्रष्टेति शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः उद्भवः शोभनो देव इति परमो मन्त्रः उद्भवः शोभनो देव इति परमो मन्त्रः ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजम् देवकी नन्दनस्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः अमृतांशोद्भवो भानुरिति बीजम् देवकी नन्दनस्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः अमृतांशोद्भवो भानुरिति बीजम् देवकी नन्दनस्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजम् देवकी नन्दनस्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य
श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजम् देवकी नन्दनस्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजम् देवकी नन्दनस्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खभृन्नन्दकी चक्रीति कीलकम् शङ्खभृन्नन्दकी चक्रीति कीलकम् शङ्खभृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् त्रिसामासामगः सामेति कवचम् त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः आनन्दं परब्रह्मेति योनिः आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः ऋतुः सुदर्शनः काल इति दिग्बन्धः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीविश्वरूप इति ध्यानम् श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः शङ्खभृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् शङ्खभृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् शङ्खभृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम्
आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः। आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुः प्रीत्यर्थे सहस्रनामपारायणे विनियोगः। आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः। शङ्खभृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः। शङ्खभृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः। शङ्खभृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः। अथ ध्यानम् अथ ध्यानम् अथ ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः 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 शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः
पीयूषवर्षैः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाः शिरोद्यौर्मुखमपि दहनो
यस्य वास्तेयमब्धिः कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशन्नमामि रम्यते तन्त्रिभुवनवपुषं विष्णुमीशन्नमामि चित्रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशन्नमामि भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशन्नमामि अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशन्नमामि अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशन्नमामि भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशन्नमामि भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशन्नमामि भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः
चित्रं रम्यते तन्त्रिभुवन वपुषौ विष्णुमीशं नमामि. So till here we had learnt in the last class. So Bhagavan gave us the opportunity to learn it once again in little more in detail. So now we will learn the new shlokas which we had not learnt in the last class. Om Namo Bhagavate Vasudevaya. ॐ नमो भगवते वासुदेवाय. ॐ नमो भगवते वासुदेवाय. शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम्. शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम्. शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम्. विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्. विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्. विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्. लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यम्. लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यम्. लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यम्. वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्. वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्. वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्. शान्ताकारं भुजगशयनं भ महाप्राण भुजग भुजगशयनं पद्मनाभं पद half the padma ma पद्मनाभं भ महाप्राण पद्मनाभं सुरेशं विश्वाधारं श and va विश्वा धा महाप्राण and दीर्घ धा विश्वाधारं गगन sadrisham. Since in the second line anuswara is followed by ga, it will be vishwadharang gagana sadrisham. Meghavarnam, gha is mahaprana, meghavarnam. Shubhangam, again bha is mahaprana, shubhangam. Lakshmi kantam, ksha and ma kshma, ka sha ma kshma. Lakshmi, me is dirgha, Lakshmi kantam, na and ta kanta, kantam. Kamala nayanam, it is Lakshmi Kantang Kamala Nayanam, since Anuswara is followed by Kakara. Kamala Nayanam Yogi Hridhyana Gamyam. Hridhya, half dha and dha mahaprana. Hridhyana Gamyam. In some texts, it is Yogi Bhirdhyana Gamyam is also there. It is just the Patya Beda, that is okay. But we follow here, in this class, we follow Yogi Hridhyana Gamyam. Both have the same meaning, almost the same meaning. So Yogi Hridhyana Gamyam. Hence it is Lakshmi Kantang Kamalanayanai Yogi Hridhyana Gamyam. Vande Vishnum Bhava Bhayaharam, Bha Mahaprana in both the places, Bhava and Bhaya. Sarva Lokaika Natham. Tha is also Mahaprana. With all this, we will chant once again. Om Namo Bhagavate Vasudevaya. Shantakaram Bhujagashayanam Padmanabham Suresham. Vishwadharang Gagana Sadrisham Meghavarnam Shubhangam. ॐ नमो भगवते वासुदेवाय. शान्ताकारं भुजगशयनं पद्म
पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासम् मेघश्यामं पीतकौशेयवासं मेघश्यामं पीतकौशेयवासम् श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षम् पुण्योपेतं पुण्डरीकायताक्षम् पुण्योपेतं पुण्डरीकायताक्षम् विष्णु वन्दे सर्वलोकैकनाथम्। विष्णुं वन्दे सर्वलोकैकनाथम् विष्णुं वन्दे सर्वलोकैकनाथम् मेघश्यामं घ इज महाप्राणा मेघश्यामं पीतकौशेयवासं पी इज दीर्घ पीतकौशेयवासं श्रीवत्साङ्कं क ख ग ग ङ ङ and क श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम there are two mahapranas there bodbha bho and bha bodbhasitangam श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम since anuswara followed by kakara
श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं थ महाप्राण मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णु वन्दे सर्वलोकैकनाथम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णु वन्दे सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानां नमः समस्तभूतानां नमः समस्तभूतानां आदिभूताय भूभृते आदिभूताय भूभृते आदिभूताय भूभृते अनेकरूपरूपाय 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 विष्णवे प्रभविष्णवे विष्णवे प्रभविष्णवे विष्णवे प्रभविष्णवे नमः समस्तभूतानां नमः here there is you can see two sas there नमः समस्तभूतानां नमः समस्तभूतानां समस्तभूतानां bha is mahaprana and ukara नमः समस्तभूतानां आदिभूताय a is dirgha आदिभूताय bhu again mahaprana and ukara dirgha bhutaya bhubhrite again both bhas are mahaprana bhubhrite aneka रूपाय विष्णवे प्रभ विष्णवे bha is mahaprana प्रभ विष्णवे नमः समस्तभूतानां आदिभूताय भूभृते नमः समस्तभूतानां
आदिभूताय भूभृते नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे अनेकरूपरूपाय विष्णवे प्रभविष्णवे अनेकरूपरूपाय विष्णवे प्रभविष्णवे नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलम् सशङ्खचक्रं सकिरीटकुण्डलम् सशङ्खचक्रं सकिरीटकुण्डलम् सपीतवस्त्रं सरसीरुहेक्षणम् सपीतवस्त्रं सरसीरुहेक्षणम् सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभम् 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 नमामि विष्णुं शिरसा चतुर्भुजम् नमामि विष्णुं शिरसा चतुर्भुजम् नमामि विष्णुं शिरसा चतुर्भुजम् सशङ्खचक्रं ख महाप्राण ख ख ख ng and for along with that ख सशङ्खचक्रं सकिरीटकुण्डलं किरीट स किरीट रीज दीर्घ किरीटकुण्डलं सपीतवस्त्रं पीज अगेन दीर्घ सपीतवस्त्रं वस्त्रं स त र 3 letters वस्त्रं सरसीरुहेक्षणं सी is again दीर्घ सरसीरुहेक्षणं सहारवक्षः सहारवक्षस्थल it is one single word so we should not split there सहारवक्षस्थल शोभिकौस्तुभं सहारवक्षस्थल शोभिकौस्तुभं स्थल थ is महाप्राण शोभि भ महाप्राण कौस्तुभं भ is महाप्राण सहारवक्षस्थल शोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं भ is महाप्राण सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम् सशङ्खचक्रं सकिरीटकुण्डलम् सपीतवस्त्रं सरसीरुहेक्षणम् सशङ्खचक्रं सकिरीटकुण्डलम् सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् सहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुं शिरसा चतुर्भुजम् सहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुं शिरसा चतुर्भुजम् सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम्
सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् अशङ्खचक्रं सकिरीटकुण्डलम् सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुं शिरसा चतुर्भुजम् सशङ्खचक्रं सकिरीटकुण्डलम् सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य छायायां पारिजातस्य छायायां पारिजातस्य हेमसिंहासनोपरि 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 आसीनमम्बुदश्यामम् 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 आयताक्षमलङ्कृतम् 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 छायायां cha is mahaprana and dirgha cha chayayam all the three letters are dirgha chayayam पारिजातस्य पारिजातस्य हेम सिंहासनोपरि it is pari it is hraswa I pari not pari pari that's all आसीनमम्बुदश्यामं sh and ya shya आसीनमम्बुदश्यामं ba is alpa prana it is not bhu ambuda आसीनमम्बुदश्यामं आयताक्षमलङ्कृतम् in the second line there are no mahapranas आयताक्षमलङ्कृतम् छायायां पारिजातस्य हेमसिंहासनोपरि छायायां पारिजातस्य हेमसिंहासनोपरि छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुम् चन्द्राननं चतुर्बाहुम् चन्द्राननं चतुर्बाहुम् श्रीवत्साङ्कितवक्षसम् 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 रुक्मिणी सत्यभामाभ्याम् रुक्मिणी सत्यभामाभ्याम्
सत्यभामाभ्यां रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये सहितं कृष्णमाश्रये सहितं कृष्णमाश्रये Chandrananam, Hafna, the and ra, 3 letters are there. Chandrananam, Chaturbahum, Chatur, since Anuswara followed by Cha, Ncha, Cha Cha Jajanya, Cha, Chandrananan Chaturbahum, Ba Refa Hu, Bahum, Shrivatsankita, Va Hafta Sa, Sa, Ankita, Nga, Nga and Ka, Ankita Vakshasam, Shrivatsankita Vakshasam, Rukmini, Ni is Dirgha, Satyabhamabhyam, Satya, Hafta, Ya, Bha is Mahaprana and Dirgha, Bha, Bhama, Bhya, again half Bha, Bha Mahaprana, Bhamabhyam, Sahitam, Krishna Mashraye, Sahitam Krishna Mashraye. चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः Kshamyatam, today we are late by 3 minutes. We closed the class and we were not able to practice also. We wanted to finish the Purva Pitika. With that, Purva Pitika is completed. In the next 1 or 2 classes, we will do the practice session of chanting these shlokas. We will chant once and then we will, all of you will get the opportunity to practice these shlokas. So practice well with the, you can listen to the video which once gets uploaded. Please practice well. Next 1 or 2 classes, we will do the practice session with all. And then we will, that's what we do in the next 1 or 2 classes. Request is also that please try to join the class couple of minutes early so that we can start sharp at 7 o'clock and then we can will get most time to learn the new shlokas. Dhanyavadaha. Ram Ram Ram. Thank you all for joining today's session. We will meet on Wednesday's class. Ram Ram Ram. राम राम राम